अथ श्री गणनायकाष्टकम्। एकदन्तं महाकायं तप्तकाञ्चनसन्निभं लम्बोदरं विशालाक्षं वन्देऽहं गणनायकं। मौञ्जीकृष्णाजिनधरं नागयज्ञोपवीतिनं बालेन्दुशुक्लामौलिं वन्देऽहं गणनायकम्। अम्बिकाहृदयानन्दं मातृभिः परिवेष्टितं भक्तप्रियं मदोन्मत्तं वन्देऽहं गणनायकम्। चित्ररत्नविचित्राङ्गं चित्रमालाविभूषितं चित्ररूपधरं देवं वन्देऽहं गणनायकम्। गजवक्त्रं सुरश्रेष्ठं कर्णचामरभूषितं पाशाङ्कुशधरं देवं वन्देऽहं गणनायकम्। मूषकोत्तममारुह्यं देवासुरमहाहवे योद्धुकामं महावीर्यं वन्देऽहं गणनायकम्। यक्षकिन्नरगन्धर्व सिद्धविद्याधरः सदा स्तूयमानं महाबाहुं वन्देऽहं गणनायकम्। सर्वविघ्नहरं देवं सर्वविघ्नविवर्जितं सर्वसिद्धिप्रदातारं वन्देऽहं गणनायकम्। गणाष्टकमिदं पुण्यं यः पठेत् सततं नरः सिद्ध्यन्ति सर्वकार्याणि विद्यावान् धनवान् भवेत्। इति श्री गणनायकाष्टकम्। अथ श्री गणेशकवचम्। गौर्युवाच एषोऽति चपलो दैत्यान् बाल्येऽपि नाशयत्यः अग्रे किं कर्म कर्तेति न जाने मुनिसत्तमा। दैत्यानानाविधा दुष्टाः साधुदेवद्रुहः खलः अतोऽस्य कण्ठे किञ्चित् त्वं रक्षार्थं बुद्धमर्हसि। मुनिरुवाच ध्यायेत् सिंहगतं विनायकममुं दिग्बाहुमाद्ये युगे त्रेतायां तु मयूरवाहनममुं षड्बाहुकं सिद्धिदं द्वापारे तु गजाननं युगभुजं रक्ताङ्गरागं विभुं तुर्ये तु द्विभुजं सीताङ्गरुचिरं सर्वार्थदं सर्वदा। विनायकः शिखां पातु परमात्मा परात्परः अतिसुन्दरकायस्तु मस्तकं सुमहोत्कटः ललाटं कश्यपः पातु भ्रूयुगं तु महोदरः नयने फालचन्द्रस्तु गजास्यस्तोष्ठपल्लवो जिह्वां पातु गृणकीडचिबुकं गिरिजासुतं वाचं विनायकः पातु दन्तान् रक्षतु दुर्मुखः श्रवणोपासपाणिस्तु नासिकां चिन्तितार्थदः गणेशस्तु मुखं कण्ठं पातु देवो गणञ्जयः स्कन्धो पातु गजस्कन्धः स्तनो विघ्नविनाशनः हृदयं गणनाथस्तु हेरम्बोजठरं महान् धराधरः पातु पार्श्वो पृष्ठं विघ्नहरः शुभः लिङ्गं गुह्यं सदा पातु वक्रतुण्डो महाबलः ग्रहकीडो जानुजङ्घे उरो मङ्गलमूर्तिमान् एकदन्तो महाबुद्धिः पादो गुल्फो सदावतुः क्षिप्रप्रसादनो बाहुपाणियासा प्रपूरकः अङ्गुलिश्च नखान् पातु पद्महस्तोरिनासनः सर्वाङ्गानि मयूरेशो विश्वव्यापी सदावतु अनुतमपि यस्थानं धूमकेतुः सदावतु आमोदस्त्वग्रतः पातु प्रमोदः पृष्ठतोऽवतु प्राञ्चां रक्षुद्बुद्धिः स आग्रेयां सिद्धिदायक दक्षिणस्यामुमापुत्रो नैऋत्यां तु गणेश्वरः
प्रतीच्यां विघ्नहर्ताव्या द्वायव्या गजकर्णकः कौबेर्यां निधिपः पाय दिशान्यामीशनन्दनः दिवाव्यादेकदंस्तस्तु रात्रौ सन्ध्यासु विघ्नहरेत् रक्षसासुरभेताल ग्रहभूतपिशाचतः पाशां कुशधरः पातु रजः सत्त्वतमः स्मृतिः ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यं च गृहान्दारान् सुतान् सखीन् सुरवायुधरः पौत्रान् मयूरेशोऽवतात् सदा कपिलो जाविकं पातु गजास्वान्विकटोऽवतु भुर्जपत्रे लिखित्वेदं यः कण्ठे धारयेत् सुधि न भयं जायते तस्य यक्षरक्षपिशाचतः त्रिसन्ध्यं जपते यस्तु वज्रसारातनुर्भवेत् यात्राकाले पठेद्यस्तु निर्विघ्नेन फलं लभेत् युद्धकाले पठेद्यस्तु विजयं चाप्नुयाद्भुतं मारणोच्चाटनाकर्ष स्तम्भमोहनकर्मणि सप्तवारं जपेदेत् दीनानामेकविंशतिः तत्तत्फलमाप्नोति साधको नात्र संशयः एकविंशतिवारं च पठेत्तावद्दिनानि यः कारागृहगतं सद्यो राजावन्ध्यं च मोचयेत् राजदर्शनवेलायां पठेदेतत्त्रिवारतः स राजानं वशं नीत्वा प्रकृतिश्च सभां जपेत् इदं गणेशकवचं कश्यपेन समीरितं मुद्गलाय च तेनाथ माण्डव्याय महर्षये मह्यं स प्रह कृपया कवचं सर्वसिद्धिदं न देयं भक्तिहीनाय देयं श्रद्धावते शुभम् अनेनास्य कृता रक्षा न बाध्यास्य भवेत् क्वचित् राक्षसासुरभेताल दैत्यदानवसम्भवा। इति श्रीगणेशपुराणे उत्तरखण्डे बालक्रीडायां गणेशकवचम्। अथ श्रीगणपतिमङ्गलाष्टकम्। गजाननाय गङ्गेय सहजाय सदात्मने गौरीप्रियतनुजाय गणेशायास्तु मङ्गलम् नागयज्ञोपवीताय नतविघ्नविनाशिने नन्द्यादिगणनाथाय नायकायास्तु मङ्गलम् ईभवक्त्राय चेन्द्रादिवन्दिताय चिदात्मने ईशानप्रेमपात्राय चेष्टदायास्तु मङ्गलम् सुमुखाय सुषुण्डाग्ने क्षिप्तामृतघटाय च सुरवृन्दनिसेव्याय सुखदायास्तु मङ्गलम् चतुर्भुजाय चन्द्रार्ध विलसन्मस्तिकाय च चरणावनतार्नर्थ तारणायास्तु मङ्गलम् वक्रतुण्डाय वटवे वन्द्याय वरदाय च विरूपाक्षसुतायास्तु विघ्ननाशाय मङ्गलम् प्रामोदामोदरूपाय सिद्धिविज्ञानरूपिणे प्रकृष्टपापनाशाय फलदायास्तु मङ्गलम् मङ्गलं गणनाथाय मङ्गलं हरसूनवे मङ्गलं विघ्नराजाय विघ्नहर्त्रेस्तु मङ्गलम् श्लोकाष्टकमिदं पुण्यं मङ्गलप्रदमातरात् पठितव्यं प्रयत्नेन सर्वविघ्ननिवृत्तये। एकदन्तं महाकायं तप्तकाञ्चनसन्निभं लम्बोदरं विशालाक्षं वन्देऽहं गणनायकं मौञ्जीकृष्णाजिनधरं नागयज्ञोपवीतिनं बालेन्दुशुकलामौलिं वन्देऽहं गणनायकम् अम्बिकाहृदयानन्दं मातृभिः परिवेष्टितं भक्तप्रियं मदोन्मन्तं वन्देऽहं गणनायकम् चित्ररत्नविचित्राङ्गं चित्रमालाविभूषितं चित्ररूपधरं देवं
वन्देऽहं गणनायकं गजवक्त्रं सुरश्रेष्ठं कर्णचामरभूषितं पाशाङ्कुशधरं देवं वन्देऽहं गणनायकं मूषकोत्तममारुह्यं देवासुरमहाहवे योद्धुकामं महावीर्यं वन्देऽहं गणनायकं यक्षकिन्नरगन्धर्व सिद्धविद्याधरः सदा स्तूयमानं महाबाहुं वन्देऽहं गणनायकं सर्वविघ्नहरं देवं सर्वविघ्नविवर्जितं सर्वसिद्धिप्रदातारं वन्देऽहं गणनायकं गणाष्टकमिदं पुण्यं यः पठेत् सततं नरः सिद्ध्यन्ति सर्वकार्याणि विद्यावान् धनवान् भवेत् इति श्री गणनायकाष्टकम्। अथ श्री गणेशकवचम्। गौर्युवाच एषोऽति चपलो दैत्यान् बाल्येऽपि नाशयत्यः अग्रे किं कर्म कर्तेति न जाने मुनिसत्तम दैत्या नानाविधा दुष्टाः साधुदेवद्रुहः खलः अतोऽस्य कण्ठे किञ्चित् त्वं रक्षार्थं बुद्धमर्हसि। मुनिरुवाच ध्यायेत् सिंहगतं विनायकममुं दिग्बाहुमाद्ये युगे त्रेतायां तु मयूरवाहनममुं षड्बाहुकं सिद्धिदं द्वापारे तु गजाननं युगभुजं रक्ताङ्गरागं विभुं तुर्ये तु द्विभुजं सीताङ्गरुचिरं सर्वार्थदं सर्वदा। विनायकः शिखां पातु परमात्मा परात्परः अतिसुन्दरकायस्तु मस्तकं सुमहोत्कटः ललाटं कश्यपः पातु भ्रूयुगं तु महोदरः नयने फालचन्द्रस्तु गजास्यस्तोष्ठपल्लवो जिह्वां पातु गृणकीडचिबुकं गिरिजासुतं वाचं विनायकः पातु दन्तान् रक्षतु दुर्मुखः श्रवणोपासपाणिस्तु नासिकां चिन्तितार्थदः गणेशस्तु मुखं कण्ठं पातु देवो गणञ्जयः स्कन्धो पातु गजस्कन्धः स्तनो विघ्नविनाशनः हृदयं गणनाथस्तु हेरम्बोजठरं महान् धराधरः पातु पार्श्वो पृष्ठं विघ्नहरः शुभः लिङ्गं गुह्यं सदा पातु वक्रतुण्डो महाबलः ग्रहकीडो जानुजङ्घे उरो मङ्गलमूर्तिमान् एकदन्तो महाबुद्धिः पादो गुल्फो सदावतुः क्षिप्रप्रसादनो बाहुपाणियासा प्रपूरकः अङ्गुलिश्च नखान् पातु पद्महस्तोरिनासनः सर्वाङ्गानि मयूरेशो विश्वव्यापी सदावतु अनुतमपि यस्थानं धूमकेतुः सदावतु आमोदस्त्वग्रतः पातु प्रमोदः पृष्ठतोऽवतु प्राञ्चां रक्षुद्बुद्धिः स आग्रेयां सिद्धिदायक दक्षिणस्यामुमापुत्रो नैऋत्यां तु गणेश्वरः प्रतीच्यां विघ्नहर्ताव्या द्वायव्या गजकर्णकः कौबेर्यां निधिपः पाय दिशान्यामीशनन्दनः दिवाव्यादेकदंस्तस्तु रात्रौ सन्ध्यासु विघ्नहरेत् रक्षसासुरभेताल ग्रहभूतपिशाचतः पाशाङ्कुशधरः पातु रजः सत्त्वतमः स्मृति ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यं च गृहान्दारान् सुतान् सखीन् सुरवायुधरः पौत्रान् मयूरेशोऽवतात् सदा कपिलो जाविकं पातु गजास्वान् विकटोऽवतु भुर्जपत्रे लिखित्वेदं यः कण्ठे धारयेत् सुधे न भजं जायते तस्य यक्षरक्षपिशाचतः
त्रिसन्ध्यं जपते यस्तु वज्रसारातनुर्भवेत्। यात्राकाले पठेद्यस्तु निर्विघ्नेन फलं लभेत्। युद्धकाले पठेद्यस्तु विजयं चाप्नुयाद्भुतम्। मारणोच्चाटनाकर्ष स्तम्भमोहनकर्मणि। सप्तवारं जपेदेत दीनानामेकविंशतिः। तत्तत्फलमाप्नोति साधको नात्र संशयः। एकविंशतिवारं च पठेत् तावद्दिनानि यः। कारागृहगतं सद्यो राजावन्ध्यं च मोचयेत्। राजदर्शनवेलायां पठेदेतत्त्रिवारतः। स राजानं वशं नीत्वा प्रकृतिश्च सभां जपेत्। इदं गणेशकवचं कश्यपेन समीरितं। मुद्गलाय च तेनाथ माण्डव्याय महर्षये। मह्यं स प्रह कृपया कवचं सर्वसिद्धिदं। न देयं भक्तिहीनाय देयं श्रद्धावते शुभम्। अनेनास्य कृता रक्षा न बाधास्य भवेत् क्वचित्। राक्षसासुरभेताल दैत्यदानवसम्भवा। इति श्रीगणेशपुराणे उत्तरखण्डे बालक्रीडायां गणेशकवचम्। अथ श्रीगणपतिमङ्गलाष्टकम्। गजाननाय गङ्गेय सहजाय सदात्मने गौरीप्रियतनुजाय गणेशायास्तु मङ्गलम्। नागयज्ञोपवीताय नतविघ्नविनाशिने नन्द्यादिगणनाथाय नायकायास्तु मङ्गलम्। ईभवक्त्राय चेन्द्रादिवन्दिताय चिदात्मने ईशानप्रेमपात्राय चेष्टदायास्तु मङ्गलम्। सुमुखाय सुषुण्डाग्ने क्षिप्तामृतघटाय च सुरवृन्दनिसेव्याय सुखदायास्तु मङ्गलम्। चतुर्भुजाय चन्द्रार्ध विलसन्मस्तिकाय च चरणावनतार्नर्थ तारणायास्तु मङ्गलम्। वक्रतुण्डाय वटवे वन्द्याय वरदाय च विरूपाक्षसुतायास्तु विघ्ननाशाय मङ्गलम्। प्रामोदामोदरूपाय सिद्धिविज्ञानरूपिणे प्रकृष्टपापनाशाय फलदायास्तु मङ्गलम्। मङ्गलं गणनाथाय मङ्गलं हरसूनवे मङ्गलं विघ्नराजाय विघ्नहर्त्रेस्तु मङ्गलम्। श्लोकाष्टकमिदं पुण्यं मङ्गलप्रदमातरात् पठितव्यं प्रयत्नेन सर्वविघ्ननिवृत्तये। एकदन्तं महाकायं तप्तकाञ्चनसन्निभं लम्बोदरं विशालाक्षं वन्देऽहं गणनायकम्। मौञ्जीकृष्णाजिनधरं नागयज्ञोपवीतिनं बालेन्दुशुकलामौलिं वन्देऽहं गणनायकम्। अम्बिकाहृदयानन्दं मातृभिः परिवेष्टितं भक्तप्रियं मदोन्मन्तं वन्देऽहं गणनायकम्। चित्ररत्नविचित्राङ्गं चित्रमालाविभूषितं चित्ररूपधरं देवं वन्देऽहं गणनायकम्। गजवक्त्रं सुरश्रेष्ठं कर्णचामरभूषितं पाशाङ्कुशधरं देवं वन्देऽहं गणनायकम्। मूषकोत्तममारुह्यं देवासुरमहाहवे योद्धुकामं महावीर्यं वन्देऽहं गणनायकम्। यक्षकिन्नरगन्धर्व सिद्धविद्याधरः सदा स्तूयमानं महाबाहुं वन्देऽहं गणनायकम्। सर्वविघ्नहरं देवं सर्वविघ्नविवर्जितं सर्वसिद्धिप्रदातारं वन्देऽहं गणनायकम्। गणाष्टकमिदं पुण्यं
यः पठेत् सततं नरः सिद्ध्यन्ति सर्वकार्याणि विद्यावान् धनवान् भवेत्। इति श्री गणनायकाष्टकम्। अथ श्री गणेशकवचम्। गौर्युवाच एषोऽति चपलो दैत्यान् बाल्येऽपि नाशयत्यहो अग्रे किं कर्म कर्तेति न जाने मुनिसत्तम। दैत्या नानाविधा दुष्टाः साधुदेवद्रुहः खलः अतोऽस्य कण्ठे किञ्चित् त्वं रक्षार्थं बुद्धमर्हसि। मुनिरुवाच ध्यायेत् सिंहगतं विनायकममुं दिग्बाहुमाद्ये युगे त्रेतायां तु मयूरवाहनममुं षड्बाहुकं सिद्धिदं द्वापारे तु गजाननं युगभुजं रक्ताङ्गरागं विभुं तुर्ये तु द्विभुजं सीताङ्गरुचिरं सर्वार्थदं सर्वदा। विनायकः शिखां पातु परमात्मा परात्परः अतिसुन्दरकायस्तु मस्तकं सुमहोत्कटः ललाटं कश्यपः पातु भ्रूयुगं तु महोदरः नयने फालचन्द्रस्तु गजास्यस्तोष्ठपल्लवो जिह्वां पातु गृणकीडचिबुकं गिरिजासुतं वाचं विनायकः पातु दन्तान् रक्षतु दुर्मुखः श्रवणोपासपाणिस्तु नासिकां चिन्तितार्थदः गणेशस्तु मुखं कण्ठं पातु देवो गणञ्जयः स्कन्धो पातु गजस्कन्धः स्तनो विघ्नविनाशनः हृदयं गणनाथस्तु हेरम्बोजठरं महान् धराधरः पातु पार्श्वो पृष्ठं विघ्नहरः शुभः लिङ्गं गुह्यं सदा पातु वक्रतुण्डो महाबलः ग्रहकीडो जानुजङ्घे उरो मङ्गलमूर्तिमान् एकदन्तो महाबुद्धिः पादो गुल्फो सदावतुः क्षिप्रप्रसादनो बाहुपाणियासा प्रपूरकः अङ्गुलिश्च नखान् पातु पद्महस्तोरिनासनः सर्वाङ्गानि मयूरेशो विश्वव्यापी सदावतु अनुत्तमपि यस्थानं धूमकेतुः सदावतु आमोदस्त्वग्रतः पातु प्रमोदः पृष्ठतोऽवतु प्राञ्चां रक्षुद्बुद्धिः स आग्रेयां सिद्धिदायक दक्षिणस्यामुमापुत्रो नैऋत्यां तु गणेश्वरः प्रतीच्यां विघ्नहर्ताव्या द्वायव्या गजकर्णकः कौबेर्यां निधिपः पाय दिशान्यामीशनन्दनः दिवाव्यादेकदंस्तस्तु रात्रौ सन्ध्यासु विघ्नहरेत् रक्षसासुरभेताल ग्रहभूतपिशाचतः पाशां कुशधरः पातु रजः सत्त्वतमः स्मृति ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यं च गृहान्दारान् सुतान् सखीन् सुरवायुधरः पौत्रान् मयूरेशो वतात् सदा कपिलो जाविकं पातु गजास्वान्विकटोऽवतु भुर्जपत्रे लिखित्वेदं यः कण्ठे धारयेत् सुधि न भजं जायते तस्य यक्षरक्षपिशाचतः त्रिसन्ध्यं जपते यस्तु वज्रसारातनुर्भवेत् यात्राकाले पठेद्यस्तु निर्विघ्नेन फलं लभेत् युद्धकाले पठेद्यस्तु विजयं चाप्नुयाद्भुतं मारणोच्चाटनाकर्ष स्तम्भमोहनकर्मणे सप्तवारं जपेदेत् दीनानामेकविंशतिः तत्तत्फलमाप्नोति साधको नात्र संशयः एकविंशतिवारं च पठेत् तावद्दिनानि यः कारागृहगतं सद्यो राजावन्ध्यं च मोचयेत् राजदर्शनवेलायां पठेदेतत्त्रिवारतः स राजानं वसन्नीत्वा प्रकृतिश्च सभां जपेत् इदं गणेशकवचं कश्यपेन समीरितं मुद्गलाय च तेनाथ माण्डव्याय महर्षये
मह्यं सप्रह कृपया कवचं सर्वसिद्धिदं न देयं भक्तिहीनाय देयं श्रद्धावते शुभम् अनेनास्य कृता रक्षा न बाधास्य भवेत् क्वचित् राक्षसासुरभेताल दैत्यदानवसम्भवा। इति श्रीगणेशपुराणे उत्तरखण्डे बालक्रीडायां गणेशकवचम्। अथ श्रीगणपतिमङ्गलाष्टकम्। गजाननाय गङ्गेय सहजाय सदात्मने गौरीप्रियतनुजाय गणेशायास्तु मङ्गलम्। नागयज्ञोपवीताय नतविघ्नविनाशिने नन्द्यादिगणनाथाय नायकायास्तु मङ्गलम्। ईभवक्त्राय चेन्द्रादिवन्दिताय चिदात्मने ईशानप्रेमपात्राय चेष्टदायास्तु मङ्गलम्। सुमुखाय सुषुण्डाग्ने क्षिप्तामृतघटाय च सुरवृन्दनिसेव्याय सुखदायास्तु मङ्गलम्। चतुर्भुजाय चन्द्रार्ध विलसन्मस्तिकाय च चरणावनतार्नर्थ तारणायास्तु मङ्गलम्। वक्रतुण्डाय वटवे वन्द्याय वरदाय च विरूपाक्षसुतायास्तु विघ्ननाशाय मङ्गलम्। प्रामोदामोदरूपाय सिद्धिविज्ञानरूपिणे प्रकृष्टपापनाशाय फलदायास्तु मङ्गलम्। मङ्गलं गणनाथाय मङ्गलं हरसूनवे मङ्गलं विघ्नराजाय विघ्नहर्त्रेस्तु मङ्गलम्। श्लोकाष्टकमिदं पुण्यं मङ्गलप्रदमातरात् पठितव्यं प्रयत्नेन सर्वविघ्ननिवृत्तये। एकदन्तं महाकायं तप्तकाञ्चनसन्निभं लम्बोदरं विशालाक्षं वन्देऽहं गणनायकं। मौञ्जीकृष्णाजिनधरं नागयज्ञोपवीतिनं बालेन्दुशुकलामौलिं वन्देऽहं गणनायकम्। अम्बिकाहृदयानन्दं मातृभिः परिवेष्टितं भक्तप्रियं मदोन्मन्तं वन्देऽहं गणनायकम्। चित्ररत्नविचित्राङ्गं चित्रमालाविभूषितं चित्ररूपधरं देवं वन्देऽहं गणनायकम्। गजवक्त्रं सुरश्रेष्ठं कर्णचामरभूषितं पाशाङ्कुशधरं देवं वन्देऽहं गणनायकम्। मूषकोत्तममारुह्यं देवासुरमहाहवे योद्धुकामं महावीर्यं वन्देऽहं गणनायकम्। यक्षकिन्नरगन्धर्व सिद्धविद्याधरः सदा स्तूयमानं महाबाहुं वन्देऽहं गणनायकम्। सर्वविघ्नहरं देवं सर्वविघ्नविवर्जितं सर्वसिद्धिप्रदातारं वन्देऽहं गणनायकम्। गणाष्टकमिदं पुण्यं यः पठेत् सततं नरः सिद्ध्यन्ति सर्वकार्याणि विद्यावान् धनवान् भवेत्। इति श्री गणनायकाष्टकम्। अथ श्री गणेशकवचम्। गौर्युवाच एषोऽति चपलो दैत्यान् बाल्येऽपि नाशयत्यहो अग्रे किं कर्म कर्तेति न जाने मुनिसत्तमा। दैत्यानानाविधा दुष्टाः साधुदेवद्रुहः खलः अतोऽस्य कण्ठे किञ्चित् त्वं रक्षार्थं बुद्धमर्हसि। मुनिरुवाच ध्यायेत् सिंहगतं विनायकममुं
दिग्बाहुमाद्ये युगे त्रेतायां तु मयूरवाहनममुं षड्बाहुकं सिद्धिदं द्वापारे तु गजाननं युगभुजं रक्ताङ्गरागं विभुं तुर्ये तु द्विभुजं सीताङ्गरुचिरं सर्वार्थदं सर्वदा विनायकः शिखां पातु परमात्मा परात्परः अतिसुन्दरकायस्तु मस्तकं सुमहोत्कटः ललाटं कश्यपः पातु भ्रूयुगं तु महोदरः नयने फालचन्द्रस्तु गजास्यस्तोष्ठपल्लवो जिह्वां पातु गृणकीडचिबुकं गिरिजासुतं वाचं विनायकः पातु दन्तान् रक्षतु दुर्मुखः श्रवणोपासपाणिस्तु नासिकां चिन्तितार्थदः गणेशस्तु मुखं कण्ठं पातु देवो गणञ्जयः स्कन्धो पातु गजस्कन्धः स्तनो विघ्नविनाशनः हृदयं गणनाथस्तु हेरम्बोजठरं महान् धराधरः पातु पार्श्वो पृष्ठं विघ्नहरः शुभः लिङ्गं गुह्यं सदा पातु वक्रतुण्डो महाबलः ग्रहकीडो जानुजङ्घे उरो मङ्गलमूर्तिमान् एकदन्तो महाबुद्धिः पादो गुल्फो सदावतुः क्षिप्रप्रसादनो बाहुपाणियासा प्रपूरकः अङ्गुलिश्च नखान् पातु पद्महस्तोरिनासनः सर्वाङ्गानि मयूरेशो विश्वव्यापी सदावतु अनुतमपि यस्थानं धूमकेतुः सदावतु आमोदस्त्वग्रतः पातु प्रमोदः पृष्ठतोऽवतु प्राञ्चां रक्षुद्बुद्धिः स आग्रेयां सिद्धिदायक दक्षिणस्यामुमापुत्रो नैऋत्यां तु गणेश्वरः प्रतीच्यां विघ्नहर्ताव्या द्वायव्या गजकर्णकः कौबेर्यां निधिपः पाय दिशान्यामीशनन्दनः दिवाव्यादेकदंस्तस्तु रात्रौ सन्ध्यासु विघ्नहरेत् रक्षसासुरभेताल ग्रहभूतपिशाचतः पाशां कुशधरः पातु रजः सत्त्वतमः स्मृति ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यं च गृहान्दारान् सुतान् सखीन् सुरवायुधरः पौत्रान् मयूरेशोऽवतात् सदा कपिलो जाविकं पातु गजास्वान्विकटोऽवतु भुर्जपत्रे लिखित्वेदं यः कण्ठे धारयेत् सुधि न भजं जायते तस्य यक्षरक्षपिशाचतः त्रिसन्ध्यं जपते यस्तु वज्रसारात् नुर्भवेत् यात्राकाले पठेद्यस्तु निर्विघ्नेन फलं लभेत् युद्धकाले पठेद्यस्तु विजयं चाप्नुयाद्भुतं मारणोच्चाटनाकर्ष स्तम्भमोहनकर्मणि सप्तवारं जपेदेत् दीनानामेकविंशतिः तत्तत्फलमाप्नोति साधको नात्र संशयः एकविंशतिवारं च पठेत्तावद्दिनानि यः कारागृहगतं सद्यो राजावन्ध्यं च मोचयेत् राजदर्शनवेलायां पठेदेतत्त्रिवारतः स राजानं वसन्नीत्वा प्रकृतिश्च सभां जपेत् इदं गणेशकवचं कश्यपेन समीरितं मुद्गलाय च तेनाथ माण्डव्याय महर्षये मह्यं स कृपया कवचं सर्वसिद्धिदं न देयं भक्तिहीनाय देयं श्रद्धावते शुभम् अनेनास्य कृता रक्षा न बाध्यास्य भवेत् क्वचित् राक्षसासुरभेताल दैत्यदानवसम्भवा। इति श्रीगणेशपुराणे उत्तरखण्डे बालक्रीडायां गणेशकवचम्। अथ श्री गणपतिमङ्गलाष्टकम्। गजाननाय गङ्गेय सहजाय सदात्मने गौरीप्रियतनुजाय गणेशायास्तु मङ्गलम्। नागयज्ञोपवीताय नतविघ्नविनाशिने नन्द्यादिगणनाथाय नायकायास्तु मङ्गलम्। ईभवक्त्राय चेन्द्रादि
वन्दिताय चिदात्मने ईशानप्रेमपात्राय चेष्टदायास्तु मङ्गलम् सुमुखाय सुषुण्डाग्ने क्षिप्तामृतघटाय च सुरवृन्दनिसेव्याय सुखदायास्तु मङ्गलम् चतुर्भुजाय चन्द्रार्ध विलसन्मस्तिकाय च चरणावनतार्नर्थ तारणायास्तु मङ्गलम् वक्रतुण्डाय वटवे वन्द्याय वरदाय च विरूपाक्षसुतायास्तु विघ्ननाशाय मङ्गलम् प्रामोदामोदरूपाय सिद्धिविज्ञानरूपिणे प्रकृष्टपापनाशाय फलदायास्तु मङ्गलम् मङ्गलं गणनाथाय मङ्गलं हरसूनवे मङ्गलं विघ्नराजाय विघ्नहर्त्रेस्तु मङ्गलम् श्लोकाष्टकमिदं पुण्यं मङ्गलप्रदमातरात् पठितव्यं प्रयत्नेन सर्वविघ्ननिवृत्तये एकदन्तं महाकायं तप्तकाञ्चनसन्निभं लम्बोदरं विशालाक्षं वन्देऽहं गणनायकं मौञ्जीकृष्णाजिनधरं नागयज्ञोपवीतिनं बालेन्दुशुकलामौलिं वन्देऽहं गणनायकम् अम्बिकाहृदयानन्दं मातृभिः परिवेष्टितं भक्तप्रियं मदोन्मन्तं वन्देऽहं गणनायकम् चित्ररत्नविचित्राङ्गं चित्रमालाविभूषितं चित्ररूपधरं देवं वन्देऽहं गणनायकम् गजवक्त्रं सुरश्रेष्ठं कर्णचामरभूषितं पाशाङ्कुशधरं देवं वन्देऽहं गणनायकम् मूषकोत्तममारुह्यं देवासुरमहाहवे योद्धुकामं महावीर्यं वन्देऽहं गणनायकम् यक्षकिन्नरगन्धर्व सिद्धविद्याधरः सदा स्तूयमानं महाबाहुं वन्देऽहं गणनायकम् सर्वविघ्नहरं देवं सर्वविघ्नविवर्जितं सर्वसिद्धिप्रदातारं वन्देऽहं गणनायकम् गणाष्टकमिदं पुण्यं यः पठेत् सततं नरः सिद्ध्यन्ति सर्वकार्याणि विद्यावान् धनवान् भवेत् इति श्री गणनायकाष्टकम्। अथ श्री गणेशकवचम्। गौर्युवाच एषोऽति चपलो दैत्यान् बाल्येऽपि नाशयत्यहो अग्रे किं कर्म कर्तेति न जाने मुनिसत्तम दैत्या नानाविधा दुष्टाः साधुदेवद्रुहः खलः अतोऽस्य कण्ठे किञ्चित् त्वं रक्षार्थं बुद्धमर्हसि। मुनिरुवाच ध्यायेत् सिंहगतं विनायकममुं दिग्बाहुमाद्ये युगे त्रेतायां तु मयूरवाहनममुं षड्बाहुकं सिद्धिदं द्वापारे तु गजाननं युगभुजं रक्ताङ्गरागं विभुं तुर्ये तु द्विभुजं सीताङ्गरुचिरं सर्वार्थदं सर्वदा। विनायकः शिखां पातु परमात्मा परात्परः अतिसुन्दरकायस्तु मस्तकं सुमहोत्कटः ललाटं कश्यपः पातु भ्रूयुगं तु महोदरः नयने फालचन्द्रस्तु गजास्यस्तोष्ठपल्लवो जिह्वां पातु गृणकीडचिबुकं गिरिजासुतं वाचं विनायकः पातु दन्तान् रक्षतु दुर्मुखः श्रवणोपासपाणिस्तु नासिकां चिन्तितार्थदः गणेशस्तु मुखं कण्ठं पातु देवो गणञ्जयः
स्कन्धो पातु गजस्कन्धः स्तनो विघ्नविनाशनः हृदयं गणनाथस्तु हेरम्बोजठरं महान् धराधरः पातु पार्श्वो पृष्ठं विघ्नहरः शुभः लिङ्गं गुह्यं सदा पातु वक्रतुण्डो महाबलः ग्रहकीर्णो जानुजङ्घे उरो मङ्गलमूर्तिमान् एकदन्तो महाबुद्धिः पादो गुल्फो सदावतुः क्षिप्रप्रसादनो बाहु पाणियासा प्रपूरकः अङ्गुलिश्च नखान् पातु पद्महस्तोरिनासनः सर्वाङ्गानि मयूरेशो विश्वव्यापी सदावतु अनुत्तमपि यस्थानं धूमकेतुः सदावतु आमोदस्त्वग्रतः पातु प्रमोदः पृष्ठतोऽवतु प्राञ्चां रक्षुद्बुद्धिः स आग्रेयां सिद्धिदायक दक्षिणस्यामुमापुत्रो नैऋत्यां तु गणेश्वरः प्रतीच्यां विघ्नहर्ताव्या द्वायव्या गजकर्णकः कौबेर्यां निधिपः पाय दिशान्यामीशनन्दनः दिवाव्यादेकदंस्तस्तु रात्रौ सन्ध्यासु विघ्नहरेत् रक्षसासुरभेताल ग्रहभूतपिशाचतः पाशाङ्कुशधरः पातु रजः सत्त्वतमः स्मृति ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यं च गृहान्दारान् सुतान् सखीन् सुरवायुधरः पौत्रान् मयूरेशोऽवतात् सदा कपिलो जाविकं पातु गजास्वान् विकटोऽवतु भुर्जपत्रे लिखित्वेदं यः कण्ठे धारयेत् सुधीः न भजं जायते तस्य यक्षरक्षपिशाचतः त्रिसन्ध्यं जपते यस्तु वज्रसारात् नुर्भवेत् यात्राकाले पठेद्यस्तु निर्विघ्नेन फलं लभेत् युद्धकाले पठेद्यस्तु विजयं चाप्नुयाद्भुतं मारणोच्चाटनाकर्ष स्तम्भमोहनकर्मणे सप्तवारं जपेदेत दीनानामेकविंशतिः तत्तत्फलमाप्नोति साधको नात्र संशयः एकविंशतिवारं च पठेत् तावद्दिनानि यः कारागृहगतं सद्यो राजावन्ध्यं च मोचयेत् राजदर्शनवेलायां पठेदेतत्त्रिवारतः स राजानं वसन्नीत्वा प्रकृतिश्च सभां जपेत् इदं गणेशकवचं कश्यपेन समीरितं मुद्गलाय च तेनाथ माण्डव्याय महर्षये मह्यं स प्रह कृपया कवचं सर्वसिद्धिदं न देयं भक्तिहीनाय देयं श्रद्धावते शुभम् अनेनास्य कृता रक्षा न बाधास्य भवेत् क्वचित् राक्षसासुरभेताल दैत्यदानवसम्भवा। इति श्रीगणेशपुराणे उत्तरखण्डे बालक्रीडायां गणेशकवचम्। अथ श्रीगणपतिमङ्गलाष्टकम्। गजाननाय गङ्गेय सहजाय सदात्मने गौरीप्रियतनुजाय गणेशायास्तु मङ्गलम् नागयज्ञोपवीताय नतविघ्नविनाशिने नन्द्यादिगणनाथाय नायकायास्तु मङ्गलम् ईभवक्त्राय चेन्द्रादिवन्दिताय चिदात्मने ईशानप्रेमपात्राय चेष्टदायास्तु मङ्गलम् सुमुखाय सुषुण्डाग्ने क्षिप्तामृतघटाय च सुरवृन्दनिसेव्याय सुखदायास्तु मङ्गलम् चतुर्भुजाय चन्द्रार्ध विलसन्मस्तिकाय च चरणावनतार्नर्थ तारणायास्तु मङ्गलम् वक्रतुण्डाय वटवे वन्द्याय वरदाय च विरूपाक्षसुतायास्तु विघ्ननाशाय मङ्गलम् प्रामोदामोदरूपाय सिद्धिविज्ञानरूपिणे प्रकृष्टपापनाशाय फलदायास्तु मङ्गलम् मङ्गलं गणनाथाय मङ्गलं हरसूनवे मङ्गलं विघ्नराजाय विघ्नहर्त्रेस्तु मङ्गलं
श्लोकाष्टकमिदं पुण्यं मङ्गलप्रदमातरात् पठितव्यं प्रयत्नेन सर्वविघ्ननिवृत्तये। एकदन्तं महाकायं तप्तकाञ्चनसन्निभं लम्बोदरं विशालाक्षं वन्देऽहं गणनायकं मौञ्जीकृष्णाजिनधरं नागयज्ञोपवीतिनं बालेन्दुशुकलामौलिं वन्देऽहं गणनायकम् अम्बिकाहृदयानन्दं मातृभिः परिवेष्टितं भक्तप्रियं मदोन्मन्तं वन्देऽहं गणनायकम् चित्ररत्नविचित्राङ्गं चित्रमालाविभूषितं चित्ररूपधरं देवं वन्देऽहं गणनायकम् गजवक्त्रं सुरश्रेष्ठं कर्णचामरभूषितं पाशाङ्कुशधरं देवं वन्देऽहं गणनायकं मूषकोत्तममारुह्यं देवासुरमहाहवे योद्धुकामं महावीर्यं वन्देऽहं गणनायकं यक्षकिन्नरगन्धर्व सिद्धविद्याधरः सदा स्तूयमानं महाबाहुं वन्देऽहं गणनायकं सर्वविघ्नहरं देवं सर्वविघ्नविवर्जितं सर्वसिद्धिप्रदातारं वन्देऽहं गणनायकं गणाष्टकमिदं पुण्यं यः पठेत् सततं नरः सिद्ध्यन्ति सर्वकार्याणि विद्यावान् धनवान् भवेत्। इति श्री गणनायकाष्टकम्। अथ श्री गणेशकवचम्। गौर्युवाच एषोऽति चपलो दैत्यान् बाल्येऽपि नाशयत्यहो अग्रे किं कर्म कर्तेति न जाने मुनिसत्तम दैत्या नानाविधा दुष्टाः साधुदेवद्रुहः खलः अतोऽस्य कण्ठे किञ्चित् त्वं रक्षार्थं बुद्धमर्हसि। मुनिरुवाच ध्यायेत् सिंहगतं विनायकममुं दिग्बाहुमाद्ये युगे त्रेतायां तु मयूरवाहनममुं षड्बाहुकं सिद्धिदं द्वापारे तु गजाननं युगभुजं रक्ताङ्गरागं विभुं तुर्ये तु द्विभुजं सीताङ्गरुचिरं सर्वार्थदं सर्वदा। विनायकः शिखां पातु परमात्मा परात्परः अतिसुन्दरकायस्तु मस्तकं सुमहोत्कटः ललाटं कश्यपः पातु भ्रूयुगं तु महोदरः नयने फालचन्द्रस्तु गजास्यस्तोष्ठपल्लवो जिह्वां पातु गृणकीडचिबुकं गिरिजासुतं वाचं विनायकः पातु दन्तान् रक्षतु दुर्मुखः श्रवणोपासपाणिस्तु नासिकां चिन्तितार्थदः गणेशस्तु मुखं कण्ठं पातु देवो गणञ्जयः स्कन्धो पातु गजस्कन्धः स्तनो विघ्नविनाशनः हृदयं गणनाथस्तु हेरम्बोजठरं महान् धराधरः पातु पार्श्वो पृष्ठं विघ्नहरः शुभः लिङ्गं गुह्यं सदा पातु वक्रतुण्डो महाबलः ग्रहकीडो जानुजङ्घे उरो मङ्गलमूर्तिमान् एकदन्तो महाबुद्धिः पादो गुल्फो सदावतुः क्षिप्रप्रसादनो बाहुपाणियासा प्रपूरकः अङ्गुलिश्च नखान् पातु पद्महस्तोरिनासनः सर्वाङ्गानि मयूरेशो विश्वव्यापी सदावतु अनुत्तमपि यस्थानं धूमकेतुः सदावतु आमोदस्त्वग्रतः पातु प्रमोदः पृष्ठतोऽवतु प्राञ्चां रक्षुत बुद्धिः स आग्रेयां सिद्धिदायक
दक्षिणस्यामुमा पुत्रो नैऋत्यां तु गणेश्वरः प्रतीच्यां विघ्नहर्ताव्या द्वायव्या गजकर्णकः कौबेर्यां निधिपः पाय दिशान्यामीशनन्दनः दिवाव्यादेकदंस्तस्तु रात्रौ सन्ध्यासु विघ्नहरेत् रक्षसासुरभेताल ग्रहभूतपिशाचतः पाशां कुशधरः पातु रजः सत्त्वतमः स्मृतिः ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यं च गृहान्दारान् सुतान् सखीन् सुरवायुधरः पौत्रान् मयूरेशोऽवतात् सदा कपिलो जाविकं पातु गजास्वान्विकटोऽवतु भुर्जपत्रे लिखित्वेदं यः कण्ठे धारयेत् सुधे न भजं जायते तस्य यक्षरक्षपिशाचतः त्रिसन्ध्यं जपते यस्तु वज्रसारात् नुर्भवेत् यात्राकाले पठेद्यस्तु निर्विघ्नेन फलं लभेत् युद्धकाले पठेद्यस्तु विजयं चाप्नुयाद्भुतं मारणोच्चाटनाकर्ष स्तम्भमोहनकर्मणे सप्तवारं जपेदेत् दीनानामेकविंशतिः तत्तत्फलमाप्नोति साधको नात्र संशयः एकविंशतिवारं च पठेत् तावद्दिनानि यः कारागृहगतं सद्यो राजावन्ध्यं च मोचयेत् राजदर्शनवेलायां पठेदेतत्त्रिवारतः स राजानं वशं नीत्वा प्रकृतिश्च सभां जपेत् इदं गणेशकवचं कश्यपेन समीरितं मुद्गलाय च तेनाथ माण्डव्याय महर्षये मह्यं स प्रहः कृपया कवचं सर्वसिद्धिदं न देयं भक्तिहीनाय देयं श्रद्धावते शुभम् अनेनास्य कृता रक्षा न बाधास्य भवेत् क्वचित् राक्षसासुरभेताल दैत्यदानवसम्भवा। इति श्रीगणेशपुराणे उत्तरखण्डे बालक्रीडायां गणेशकवचम्। अथ श्री गणपतिमङ्गलाष्टकम्। गजाननाय गङ्गेय सहजाय सदात्मने गौरीप्रियतनुजाय गणेशायास्तु मङ्गलम् नागयज्ञोपवीताय नतविघ्नविनाशिने नन्द्यादिगणनाथाय नायकायास्तु मङ्गलम् ईभवक्त्राय चेन्द्रादिवन्दिताय चिदात्मने ईशानप्रेमपात्राय चेष्टदायास्तु मङ्गलम् सुमुखाय सुषुण्डाग्ने क्षिप्तामृतघटाय च सुरवृन्दनिसेव्याय सुखदायास्तु मङ्गलम् चतुर्भुजाय चन्द्रार्ध विलसन्मस्तिकाय च चरणावनतार्नर्थ तारणायास्तु मङ्गलम् वक्रतुण्डाय वटवे वन्द्याय वरदाय च विरूपाक्षसुतायास्तु विघ्ननाशाय मङ्गलम् प्रामोदामोदरूपाय सिद्धिविज्ञानरूपिणे प्रकृष्टपापनाशाय फलदायास्तु मङ्गलम् मङ्गलं गणनाथाय मङ्गलं हरसूनवे मङ्गलं विघ्नराजाय विघ्नहर्त्रेस्तु मङ्गलम् श्लोकाष्टकमिदं पुण्यं मङ्गलप्रदमातरात् पठितव्यं प्रयत्नेन सर्वविघ्ननिवृत्तये। एकदन्तं महाकायं तप्तकाञ्चनसन्निभं लम्बोदरं विशालाक्षं वन्देऽहं गणनायकं मौञ्जीकृष्णाजिनधरं नागयज्ञोपवीतिनं बालेन्दुशुकलामौलिं वन्देऽहं गणनायकम् अम्बिकाहृदयानन्दं मातृभिः परिवेष्टितं भक्तप्रियं मदोन्मन्तं वन्देऽहं गणनायकम् चित्ररत्नविचित्राङ्गं चित्रमालाविभूषितं
चित्ररूपधरं देवं वन्देऽहं गणनायकं गजवक्त्रं सुरश्रेष्ठं कर्णचामरभूषितं पाशाङ्कुशधरं देवं वन्देऽहं गणनायकं मूषकोत्तममारुह्यं देवासुरमहाहवे योद्धुकामं महावीर्यं वन्देऽहं गणनायकं यक्षकिन्नरगन्धर्व सिद्धविद्याधरः सदा स्तूयमानं महाबाहुं वन्देऽहं गणनायकं सर्वविघ्नहरं देवं सर्वविघ्नविवर्जितं सर्वसिद्धिप्रदातारं वन्देऽहं गणनायकं गणाष्टकमिदं पुण्यं यः पठेत् सततं नरः सिद्ध्यन्ति सर्वकार्याणि विद्यावान् धनवान् भवेत् इति श्री गणनायकाष्टकम्। अथ श्री गणेशकवचम्। गौर्युवाच एषोऽति चपलो दैत्यान् बाल्येऽपि नाशयत्यहो अग्रे किं कर्म कर्तेति न जाने मुनिसत्तमा दैत्यानानाविधा दुष्टाः साधुदेवद्रुहः खलः अतोऽस्य कंठे किञ्चित् त्वं रक्षार्थं बुद्धमर्हसि। मुनिरुवाच ध्यायेत् सिंहगतं विनायकममुं दिग्बाहुमाद्ये युगे त्रेतायां तु मयूरवाहनममुं षड्बाहुकं सिद्धिदं द्वापारे तु गजाननं युगभुजं रक्ताङ्गरागं विभुं तुर्ये तु द्विभुजं सीताङ्गरुचिरं सर्वार्थदं सर्वदा। विनायकः शिखां पातु परमात्मा परात्परः अतिसुन्दरकायस्तु मस्तकं सुमहोत्कटः ललाटं कश्यपः पातु भ्रूयुगं तु महोदरः नयने फालचन्द्रस्तु गजास्यस्तोष्ठपल्लवो जिह्वां पातु गृणकीडचिबुकं गिरिजासुतं वाचं विनायकः पातु दन्तान् रक्षतु दुर्मुखः श्रवणोपासपाणिस्तु नासिकां चिन्तितार्थदः गणेशस्तु मुखं कण्ठं पातु देवो गणञ्जयः स्कन्धो पातु गजस्कन्धः स्तनो विघ्नविनाशनः हृदयं गणनाथस्तु हेरम्बोजठरं महान् धराधरः पातु पार्श्वो पृष्ठं विघ्नहरः शुभः लिङ्गं गुह्यं सदा पातु वक्रतुण्डो महाबलः ग्रहकीडो जानुजङ्घे उरो मङ्गलमूर्तिमान् एकदन्तो महाबुद्धिः पादो गुल्फो सदावतुः क्षिप्रप्रसादनो बाहुपाणियासा प्रपूरकः अङ्गुलिश्च नखान् पातु पद्महस्तोरिनासनः सर्वाङ्गानि मयूरेशो विश्वव्यापी सदावतु अनुत्तमपि यस्थानं धूमकेतुः सदावतु आमोदस्त्वग्रतः पातु प्रमोदः पृष्ठतोऽवतु प्राञ्चां रक्षुद्बुद्धिः स आग्रेयां सिद्धिदायक दक्षिणस्यामुमापुत्रो नैऋत्यां तु गणेश्वरः प्रतीच्यां विघ्नहर्ताव्या द्वायव्या गजकर्णकः कौबेर्यां निधिपः पाय दिशान्यामीशनन्दनः दिवाव्यादेकदंस्तस्तु रात्रौ सन्ध्यासु विघ्नहरेत् रक्षसासुरभेताल ग्रहभूतपिशाचतः पाशाङ्कुशधरः पातु रजः सत्त्वतमः स्मृति ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यं च गृहान्दारान् सुतान् सखीन् सुरवायुधरः पौत्रान् मयूरेशो वतात् सदा कपिलो जाविकं पातु गजास्वान्विकटोऽवतु भुर्जपत्रे लिखित्वेदं यः कण्ठे धारयेत् सुधि न भजं जायते तस्य
यक्षरक्षपिशाचतः त्रिसन्ध्यं जपते यस्तु वज्रसारातनुर्भवेत् यात्राकाले पठेद्यस्तु निर्विघ्नेन फलं लभेत् युद्धकाले पठेद्यस्तु विजयं चाप्नुयाद्भुतं मारणोच्चाटनाकर्ष स्तम्भमोहनकर्मणि सप्तवारं जपेदेत् दीनानामेकविंशतिः तत्तत्फलमाप्नोति साधको नात्र संशयः एकविंशतिवारं च पठेत् तावद्दिनानि यः कारागृहगतं सद्यो राजावन्ध्यं च मोचयेत् राजदर्शनवेलायां पठेदेतत्त्रिवारतः स राजानं वशं नीत्वा प्रकृतिश्च सभां जपेत् इदं गणेशकवचं कश्यपेन समीरितं मुद्गलाय च तेनाथ माण्डव्याय महर्षये मह्यं स कृपया कवचं सर्वसिद्धिदं न देयं भक्तिहीनाय देयं श्रद्धावते शुभम् अनेनास्य कृता रक्षा न बाधास्य भवेत् क्वचित् राक्षसासुरभेताल दैत्यदानवसम्भवा। इति श्रीगणेशपुराणे उत्तरखण्डे बालक्रीडायां गणेशकवचम्। अथ श्रीगणपतिमङ्गलाष्टकम्। गजाननाय गङ्गेय सहजाय सदात्मने गौरीप्रियतनुजाय गणेशायास्तु मङ्गलम् नागयज्ञोपवीताय नतविघ्नविनाशिने नन्द्यादिगणनाथाय नायकायास्तु मङ्गलम् ईभवक्त्राय चेन्द्रादिवन्दिताय चिदात्मने ईशानप्रेमपात्राय चेष्टदायास्तु मङ्गलम् सुमुखाय सुषुण्डाग्ने क्षिप्तामृतघटाय च सुरवृन्दनिसेव्याय सुखदायास्तु मङ्गलम् चतुर्भुजाय चन्द्रार्ध विलसन्मस्तिकाय च चरणावनतार्नर्थ तारणायास्तु मङ्गलम् वक्रतुण्डाय वटवे वन्द्याय वरदाय च विरूपाक्षसुतायास्तु विघ्ननाशाय मङ्गलम् प्रामोदामोदरूपाय सिद्धिविज्ञानरूपिणे प्रकृष्टपापनाशाय फलदायास्तु मङ्गलम् मङ्गलं गणनाथाय मङ्गलं हरसूनवे मङ्गलं विघ्नराजाय विघ्नहर्त्रेस्तु मङ्गलम् श्लोकाष्टकमिदं पुण्यं मङ्गलप्रदमातरात् पठितव्यं प्रयत्नेन सर्वविघ्ननिवृत्तये। एकदन्तं महाकायं तप्तकाञ्चनसन्निभं लम्बोदरं विशालाक्षं वन्देऽहं गणनायकं मौञ्जीकृष्णाजिनधरं नागयज्ञोपवीतिनं बालेन्दुशुकलामौलिं वन्देऽहं गणनायकम् अम्बिकाहृदयानन्दं मातृभिः परिवेष्टितं भक्तप्रियं मदोन्मन्तं वन्देऽहं गणनायकम् चित्ररत्नविचित्राङ्गं चित्रमालाविभूषितं चित्ररूपधरं देवं वन्देऽहं गणनायकम् गजवक्त्रं सुरश्रेष्ठं कर्णचामरभूषितं पाशाङ्कुशधरं देवं वन्देऽहं गणनायकम् मूषकोत्तममारुह्यं देवासुरमहाहवे योद्धुकामं महावीर्यं वन्देऽहं गणनायकम् यक्षकिन्नरगन्धर्व सिद्धविद्याधरः सदा स्तूयमानं महाबाहुं वन्देऽहं गणनायकम् सर्वविघ्नहरं देवं सर्वविघ्नविवर्जितं सर्वसिद्धिप्रदातारं वन्देऽहं गणनायकम्
गणाष्टकमिदं पुण्यं यः पठेत् सततं नरः सिद्ध्यन्ति सर्वकार्याणि विद्यावान् धनवान् भवेत्। इति श्री गणनायकाष्टकम्। अथ श्री गणेशकवचम्। गौर्युवाच एषोऽति चपलो दैत्यान् बाल्येऽपि नाशयत्यहुः अग्रे किं कर्म कर्तेति न जाने मुनिसत्तम। दैत्या नानाविधा दुष्टाः साधुदेवद्रुहः खलः अतोऽस्य कण्ठे किञ्चित् त्वं रक्षार्थं बुद्धमर्हसि। मुनिरुवाच ध्यायेत् सिंहगतं विनायकममुं दिग्बाहुमाद्ये युगे त्रेतायां तु मयूरवाहनममुं षड्बाहुकं सिद्धिदं द्वापारे तु गजाननं युगभुजं रक्ताङ्गरागं विभुं तुर्ये तु द्विभुजं सीताङ्गरुचिरं सर्वार्थदं सर्वदा। विनायकः शिखां पातु परमात्मा परात्परः अतिसुन्दरकायस्तु मस्तकं सुमहोत्कटः ललाटं कश्यपः पातु भ्रूयुगं तु महोदरः नयने फालचन्द्रस्तु गजास्यस्तोष्ठपल्लवो जिह्वां पातु गृणकीडचिबुकं गिरिजासुतं वाचं विनायकः पातु दन्तान् रक्षतु दुर्मुखः श्रवणोपासपाणिस्तु नासिकां चिन्तितार्थदः गणेशस्तु मुखं कण्ठं पातु देवो गणञ्जयः स्कन्धो पातु गजस्कन्धः स्तनो विघ्नविनाशनः हृदयं गणनाथस्तु हेरम्बोजठरं महान् धराधरः पातु पार्श्वो पृष्ठं विघ्नहरः शुभः लिङ्गं गुह्यं सदा पातु वक्रतुण्डो महाबलः ग्रहकीडो जानुजङ्घे उरो मङ्गलमूर्तिमान् एकदन्तो महाबुद्धिः पादो गुल्फो सदावतुः क्षिप्रप्रसादनो बाहुपाणियासा प्रपूरकः अङ्गुलिश्च नखान् पातु पद्महस्तोरिनासनः सर्वाङ्गानि मयूरेशो विश्वव्यापी सदावतु अनुतमपि यस्थानं धूमकेतुः सदावतु आमोदस्त्वग्रतः पातु प्रमोदः पृष्ठतोऽवतु प्राञ्चां रक्षुद्बुद्धिः स आग्रेयां सिद्धिदायक दक्षिणस्यामुमापुत्रो नैऋत्यां तु गणेश्वरः प्रतीच्यां विघ्नहर्ताव्या द्वायव्या गजकर्णकः कौबेर्यां निधिपः पाय दिशान्यामीशनन्दनः दिवाव्यादेकदंस्तस्तु रात्रौ सन्ध्यासु विघ्नहरेत् रक्षसासुरभेताल ग्रहभूतपिशाचतः पाशाङ्कुशधरः पातु रजः सत्त्वतमः स्मृति ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यं च गृहान्दारान् सुतान् सखीन् सुरवायुधरः पौत्रान् मयूरेशोऽवतात् सदा कपिलो जाविकं पातु गजास्वान् विकटोऽवतु भुर्जपत्रे लिखित्वेदं यः कण्ठे धारयेत् सुधीः न भजं जायते तस्य यक्षरक्षपिशाचतः त्रिसन्ध्यं जपते यस्तु वज्रसारात् नुर्भवेत् यात्राकाले पठेद्यस्तु निर्विघ्नेन फलं लभेत् युद्धकाले पठेद्यस्तु विजयं चाप्नुयाद्भुतं मारणोच्चाटनाकर्ष स्तम्भमोहनकर्मणि सप्तवारं जपेदेत दीनानामेकविंशतिः तत्तत्फलमाप्नोति साधको नात्र संशयः एकविंशतिवारं च पठेत् तावद्दिनानि यः कारागृहगतं सद्यो राजावन्ध्यं च मोचयेत् राजदर्शनवेलायां पठेदेतत्त्रिवारतः स राजानं वसन्नीत्वा प्रकृतिश्च सभां जपेत् इदं गणेशकवचं कश्यपेन समीरितं मुद्गलाय च तेनाथ
माण्डव्याय महर्षये मह्यं स प्रह कृपया कवचं सर्वसिद्धिदं न देयं भक्तिहीनाय देयं श्रद्धावते शुभम् अनेनास्य कृता रक्षा न बाधास्य भवेत् क्वचित् राक्षसासुरभेताल दैत्यदानवसम्भवा। इति श्रीगणेशपुराणे उत्तरखण्डे बालक्रीडायां गणेशकवचम्। अथ श्रीगणपतिमङ्गलाष्टकम्। गजाननाय गङ्गेय सहजाय सदात्मने गौरीप्रियतनुजाय गणेशायास्तु मङ्गलम्। नागयज्ञोपवीताय नतविघ्नविनाशिने नन्द्यादिगणनाथाय नायकायास्तु मङ्गलम्। ईभवक्त्राय चेन्द्रादिवन्दिताय चिदात्मने ईशानप्रेमपात्राय चेष्टदायास्तु मङ्गलम्। सुमुखाय सुषुण्डाग्ने क्षिप्तामृतघटाय च सुरवृन्दनिसेव्याय सुखदायास्तु मङ्गलम्। चतुर्भुजाय चन्द्रार्ध विलसन्मस्तिकाय च चरणावनतार्नर्थ तारणायास्तु मङ्गलम्। वक्रतुण्डाय वटवे वन्द्याय वरदाय च विरूपाक्षसुतायास्तु विघ्ननाशाय मङ्गलम्। प्रामोदामोदरूपाय सिद्धिविज्ञानरूपिणे प्रकृष्टपापनाशाय फलदायास्तु मङ्गलम्। मङ्गलं गणनाथाय मङ्गलं हरसूनवे मङ्गलं विघ्नराजाय विघ्नहर्त्रेस्तु मङ्गलम्। श्लोकाष्टकमिदं पुण्यं मङ्गलप्रदमातरात् पठितव्यं प्रयत्नेन सर्वविघ्ननिवृत्तये। एकदन्तं महाकायं तप्तकाञ्चनसन्निभं लम्बोदरं विशालाक्षं वन्देऽहं गणनायकम्। मौञ्जीकृष्णाजिनधरं नागयज्ञोपवीतिनं बालेन्दुशुकलामौलिं वन्देऽहं गणनायकम्। अम्बिकाहृदयानन्दं मातृभिः परिवेष्टितं भक्तप्रियं मदोन्मन्तं वन्देऽहं गणनायकम्। चित्ररत्नविचित्राङ्गं चित्रमालाविभूषितं चित्ररूपधरं देवं वन्देऽहं गणनायकम्। गजवक्त्रं सुरश्रेष्ठं कर्णचामरभूषितं पाशाङ्कुशधरं देवं वन्देऽहं गणनायकम्। मूषकोत्तममारुह्यं देवासुरमहाहवे योद्धुकामं महावीर्यं वन्देऽहं गणनायकम्। यक्षकिन्नरगन्धर्व सिद्धविद्याधरः सदा स्तूयमानं महाबाहुं वन्देऽहं गणनायकम्। सर्वविघ्नहरं देवं सर्वविघ्नविवर्जितं सर्वसिद्धिप्रदातारं वन्देऽहं गणनायकम्। गणाष्टकमिदं पुण्यं यः पठेत् सततं नरः सिद्ध्यन्ति सर्वकार्याणि विद्यावान् धनवान् भवेत्। इति श्री गणनायकाष्टकम्। अथ श्री गणेशकवचम्। गौर्युवाच एषोऽति चपलो दैत्यान् बाल्येऽपि नाशयत्यहो अग्रे किं कर्म कर्तेति न जाने मुनिसत्तम। दैत्यानानाविधा दुष्टाः साधुदेवद्रुहः खलः अतोऽस्य कण्ठे किञ्चित् त्वं रक्षार्थं बुद्धमर्हसि। मुनिरुवाच
ध्यायेत् सिंहगतं विनायकममुं दिग्बाहुमाद्ये युगे। त्रेतायां तु मयूरवाहनममुं षड्बाहुकं सिद्धिदम्। द्वापारे तु गजाननं युगभुजं रक्ताङ्गरागं विभुं। तुर्ये तु द्विभुजं सीताङ्गरुचिरं सर्वार्थदं सर्वदा। विनायकः शिखां पातु परमात्मा परात्परः। अतिसुन्दरकायस्तु मस्तकं सुमहोत्कटः। ललाटं कश्यपः पातु भ्रूयुगं तु महोदरः। नयने फालचन्द्रस्तु गजास्यस्तोष्ठपल्लवो। जिह्वां पातु गृणकीडचिबुकं गिरिजासुतं। वाचं विनायकः पातु दन्तान् रक्षतु दुर्मुखः। श्रवणोपासपाणिस्तु नासिकां चिन्तितार्थदः। गणेशस्तु मुखं कण्ठं पातु देवो गणञ्जयः। स्कन्धो पातु गजस्कन्धः स्तनो विघ्नविनाशनः। हृदयं गणनाथस्तु हेरम्बोजठरं महान्। धराधरः पातु पार्श्वो पृष्ठं विघ्नहरः शुभः। लिङ्गं गुह्यं सदा पातु वक्रतुण्डो महाबलः। ग्रहकीडो जानुजङ्घे उरो मङ्गलमूर्तिमान्। एकदन्तो महाबुद्धिः पादो गुल्फो सदावतुः। क्षिप्रप्रसादनो बाहुपाणियासा प्रपूरकः। अङ्गुलिश्च नखान् पातु पद्महस्तोरिनासनः। सर्वाङ्गानि मयूरेशो विश्वव्यापी सदावतु। अनुत्तमपि यस्थानं धूमकेतुः सदावतु। आमोदस्त्वग्रतः पातु प्रमोदः पृष्ठतोऽवतु। प्राञ्चां रक्षुद्बुद्धिः स आग्रेयां सिद्धिदायक। दक्षिणस्यामुमापुत्रो नैऋत्यां तु गणेश्वरः। प्रतीच्यां विघ्नहर्ताव्या द्वायव्या गजकर्णकः। कौबेर्यां निधिपः पाय दिशान्यामीशनन्दनः। दिवाव्यादेकदंस्तस्तु रात्रौ सन्ध्यासु विघ्नहरेत्। रक्षसासुरभेताल ग्रहभूतपिशाचतः। पाशां कुशधरः पातु रजः सत्त्वतमः स्मृतिः। ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं। वपुर्धनं च धान्यं च गृहान्दारान् सुतान् सखीन्। सुरवायुधरः पौत्रान् मयूरेशो वतात् सदा। कपिलो जाविकं पातु गजास्वान्विकटोऽवतु। भुर्जपत्रे लिखित्वेदं यः कण्ठे धारयेत् सुधीः। न भयं जायते तस्य यक्षरक्षपिशाचतः। त्रिसन्ध्यं जपते यस्तु वज्रसारातनुर्भवेत्। यात्राकाले पठेद्यस्तु निर्विघ्नेन फलं लभेत्। युद्धकाले पठेद्यस्तु विजयं चाप्नुयाद्भुतं। मारणोच्चाटनाकर्ष स्तम्भमोहनकर्मणे। सप्तवारं जपेदेत् दीनानामेकविंशतिः। तत्तत्फलमाप्नोति साधको नात्र संशयः। एकविंशतिवारं च पठेत् तावद्दिनानि यः। कारागृहगतं सद्यो राजावन्ध्यं च मोचयेत्। राजदर्शनवेलायां पठेदेतत्त्रिवारतः। स राजानं वसन्नीत्वा प्रकृतिश्च सभां जपेत्। इदं गणेशकवचं कश्यपेन समीरितं। मुद्गलाय च तेनाथ माण्डव्याय महर्षये। मह्यं स प्रहः कृपया कवचं सर्वसिद्धिदं। न देयं भक्तिहीनाय देयं श्रद्धावते शुभम्। अनेनास्य कृता रक्षा न बाधास्य भवेत् क्वचित्। राक्षसासुरभेताल दैत्यदानवसम्भवा। इति श्रीगणेशपुराणे उत्तरखण्डे बालक्रीडायां गणेशकवचम्। अथ श्रीगणपतिमङ्गलाष्टकम्। गजाननाय गङ्गेयसहजाय सदात्मने गौरीप्रियतनुजाय गणेशायास्तु मङ्गलम्। नागयज्ञोपवीताय नतविघ्नविनाशिने नन्द्यादिगणनाथाय नायकायास्तु मङ्गलम्।
ईभवक्त्राय चेन्द्रादि वन्दिताय चिदात्मने ईशानप्रेमपात्राय चेष्टदायास्तु मङ्गलम् सुमुखाय सुषुण्डाग्ने क्षिप्तामृतघटाय च सुरवृन्दनिसेव्याय सुखदायास्तु मङ्गलम् चतुर्भुजाय चन्द्रार्ध विलसन्मस्तिकाय च चरणावनतार्नर्थ तारणायास्तु मङ्गलम् वक्रतुण्डाय वटवे वन्द्याय वरदाय च विरूपाक्षसुतायास्तु विघ्ननाशाय मङ्गलम् प्रामोदामोदरूपाय सिद्धिविज्ञानरूपिणे प्रकृष्टपापनाशाय फलदायास्तु मङ्गलम् मङ्गलं गणनाथाय मङ्गलं हरसूनवे मङ्गलं विघ्नराजाय विघ्नहर्त्रेस्तु मङ्गलम् श्लोकाष्टकमिदं पुण्यं मङ्गलप्रदमातरात् पठितव्यं प्रयत्नेन सर्वविघ्ननिवृत्तये।